नमस्कारः। न्यायसिद्धान्तमुक्तावल्याः पाठे पुनः भवतां स्वागतम्। अत्र तावत् विगतदिने क्षणिकविज्ञानस्य आत्मत्वं कुतो न सम्भवति इति प्रतिपादितम्। क्षणिकविज्ञानस्य आत्मत्वं खण्डितम्। इदानीं तावत् नित्यविज्ञानस्य आत्मत्वं कुतो न भवितुमर्हति इति प्रतिपादयितुं ग्रन्थः प्रारभ्यते। तत्र वेदान्तिनस्तावत् नित्यविज्ञानस्यैव आत्मत्वं स्वीकुर्वन्ति। तथा च तेषाम् अयं सिद्धान्तो भवति यत् सच्चिदानन्दात्मकं ब्रह्म तदेव आत्मपदार्थः भवति। तर्हि आत्मत्वमपि सच्चिदानन्दस्यैव भवति। सच्चिदानन्दस्तु नित्यविज्ञानात्मकः, अतएव नित्यविज्ञानस्वरूपः। अतएव नित्यविज्ञानस्यैव आत्मत्वं भवति वस्तुतः इति तेषाम् अभिमतं विद्यते। तदेव मतम् इदानीं खण्डयितुं प्रारभ्यते। तर्हि प्रथमं तावत् नित्यविज्ञानात्मवादिमतम् उपस्थाप्यते। अस्तु, तर्हि क्षणिकविज्ञाने गौरवात् नित्यविज्ञानमेवात्मा, अविनाशी वारेयमात्मा, सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि श्रुतेश्च इति चेत् न। तत्र एवमुच्यते यत् क्षणिकविज्ञाने तावत् गौरवं भवति। क्षणिकविज्ञानम् आत्मा भवति इति स्वीक्रियते चेत् तर्हि तत्र महद्गौरवं। कुतः? यतोहि एकमेव विज्ञानं न भवति, प्रतिक्षणं विज्ञानं भिन्नं भवति। अतएव प्रतिक्षणं विज्ञानस्य भेदात् यदि क्षणिकविज्ञानस्य आत्मत्वं स्वीक्रियते तर्हि अनन्तानां विज्ञानानाम् आत्मत्वं स्वीकरणीयं भविष्यति इति महद्गौरवम्। तर्हि इमं गौरवदोषं निराकर्तुं क्षणिकविज्ञानस्य आत्मत्वम् अपहाय नित्यविज्ञानस्यैव आत्मत्वं स्वीकरणीयम् इति सिद्धान्तः इति पक्षः विद्यते वेदान्तिना। तदेवाह अस्तु, तर्हि क्षणिकविज्ञाने गौरवात्। क्षणिकविज्ञाने कथं गौरवं भवति इति तु प्राक् प्रतिपादितम्। नित्यविज्ञानस्य आत्मत्वस्वीकारे तु गौरवं नास्ति, यतोहि एकस्यैव नित्यविज्ञानस्य स्वीकारात् महल्लाघवम्। तर्हि नित्यविज्ञानमेवात्मा, तत्र श्रुतीनामपि प्रामाण्यं योजयितुं शक्यम्। नित्यविज्ञानस्य आत्मत्वस्वीकारे श्रुतीनामपि प्रामाण्यं भवति, प्रामाण्यं योजयितुं शक्यम् इति पक्षः। तदेवाह अविनाशी वा अरे अयमात्मा, अयम् आत्मा अविनाशी। तर्हि अयमात्मा अविनाशी इति प्रोक्तमस्ति। पुनः सत्यं ज्ञानम् अनन्तं ब्रह्म, सत्यमस्ति, ज्ञानमस्ति, अनन्तमस्ति ब्रह्म इति रीत्या ज्ञानस्यैव आत्मत्वं प्रतिपादितम्। तर्हि अनया रीत्या नित्यविज्ञानस्य आत्मत्वं प्रतिपादितमस्ति। तर्हि नित्यविज्ञानमेव आत्मा इति स्वीकर्तव्यं। तथा स्वीकारे उपनिषदामपि सामञ्जस्यं भवति, उपनिषदामपि सङ्गतिर्भवति। तर्हि अनया रीत्या पूर्वपक्षे उपस्थापिते ग्रन्थकारः तत्समाधातुं तन्मतं खण्डयितुमाह इति चेत् न। तत्र खण्डने प्रथमं वदति ये तावत् केचन दोषाः क्षणिकविज्ञानस्य आत्मत्वस्वीकारे प्रदर्शिताः ते दोषाः अस्मिन्नपि पक्षे विद्यन्ते एव। तथा हि पूर्वम् एवं नित्यविज्ञानस्य आत्मत्वस्वीकारे पक्षः प्रदर्शितः आसीत्, विकल्पः समुपस्थापितः आसीत् यत् कस्य आत्मत्वं स्वीकर्तव्यं, कस्य विज्ञानस्य, निर्विषयकस्य ज्ञानस्य, सविषयकस्य वा ज्ञानस्य।
तर्हि निर्विषयस्य ज्ञानस्य यदि आत्मत्वं स्वीक्रियते तर्हि निर्विषयस्य ज्ञानत्वे किमपि प्रमाणं नास्ति। निर्विषयस्य ज्ञानत्वं स्वीकर्तुमेव न शक्यम्। पुनश्च सविषयकस्य ज्ञानस्य यदि आत्मत्वं स्वीक्रियते तर्हि कस्तावद् विषयः तस्य ज्ञानस्य। यतो हि सुषुप्तिकाले तस्य आत्मनः कश्चन विषयः विद्यते इति नैव प्रतीयते, नैव अनुभूयते, तर्हि सविषयत्वं तस्य असम्भवम्। यतो हि यत्किंचित् विषय तत्र एवमपि प्रतिपादितमासीत्, एवमपि आक्षिप्तमासीत् यत् यत्किंचित् विषयकत्वे विनिगमना नास्ति। यत्किंचित् विषयकत्वे कस्य विषयत्वं स्यात् कस्य विषयत्वं न भवेत् इति निर्धारणे काचित् युक्तिर्नास्ति। यदि तावत् सर्वविषयकत्वं तर्हि सर्वस्यापि लोकस्य सर्वज्ञतापत्तिः। सर्वोऽपि लोकः सर्वज्ञो भवेत्। यतो हि सर्वविषयकज्ञानवत् ज्ञानमेव आत्मा। तर्हि सर्वविषयकं ज्ञानमेव यदि आत्मा भवति तर्हि सर्वविषयकज्ञानस्य सर्वस्यापि लोकस्य सर्वविषयकज्ञानरूपत्वात् सर्वज्ञत्वापत्तिः। तर्हि सर्वज्ञत्वापत्तिभिया एतत् नैव स्वीकर्तुं शक्यं यत् सर्वविषयकं तज्ज्ञानं भवति। यत्किंचित् विषयकत्वमपि न स्वीकर्तुं शक्यं यतो हि तत्र विनिगमना नास्ति, काचित् एकतरपक्षपातिनी युक्तिर्नास्ति। विनिगमना तावद् भवति एकतरपक्षपातिनी युक्तिः, अर्थात् द्वयोः पक्षयोः एकं पक्षं साधयितुं या युक्तिः समर्था सा युक्तिः विनिगमना प्रोच्यते। तर्हि सविषयकत्वस्वीकारे यत्किंचित् विषयकत्वं यदि स्वीक्रियते तर्हि किं विषयकस्य ज्ञानस्य आत्मत्वं स्वीकर्तव्यम्, अत्र काचित् विनिगमना न प्रदर्शयितुं शक्यते, न काचित् युक्तिः दर्शयितुं शक्या। तदेवाह ग्रन्थकारः तस्य सविषयत्वासम्भवस्य दर्शितत्वात्। तस्य सविषयकत्वं न सम्भवति इति तु पूर्वमेव प्रदर्शितम्। यदि भवान् वदति अस्तु नाम तस्य सविषयकत्वं न भवति, निर्विषयकस्यैव ज्ञानस्य आत्मत्वं स्वीकर्तव्यं, तर्हि आह निर्विषयस्य ज्ञानत्वे मानाभावात् निर्विषयकं किमपि ज्ञानं भवति इति न स्वीकर्तुं शक्यं। निर्विषयकस्य ज्ञानस्य स्वीकारे किञ्चित् प्रमाणं नास्ति। निर्विषयस्य ज्ञानत्वे किञ्चित् प्रमाणं नास्ति, अर्थात् निर्विषयकमपि ज्ञानं भवति, अत्र कश्चन अनुभवः न प्रमाणीकर्तुं शक्यः। तत्र अयम् अभिप्रायः, यः कश्चनापि अनुभवः यत् किञ्चिदपि ज्ञानम् अस्माकम् अनुभवमार्गम् अवतरति तत् सर्वमपि ज्ञानं सविषयकमेव भवति। निर्विषयकं ज्ञानं कदाचिदपि अस्माकम् अनुभवपथं नावतरति। अतएव निर्विषयस्य ज्ञानत्वे मानाभावात् इति प्रोक्तम्। सविषयकत्वस्यापि अननुभवात् अतो विज्ञानादिभिन्नो नित्यात्मेति सिद्धम्। तर्हि तत्र सुषुप्त्यादिदशायां कस्यचन सविषयकस्य ज्ञानस्य अनुभवस्तु न भवति। यतो हि तत्र कश्चन एतादृशः अनुभवो नास्ति यः अनुभवः तदानीं कस्यचन ज्ञानस्य सत्तां साधयेत्। अतएव सविषयकत्वस्य अननुभवात् सविषयकत्वस्य अनुभवो न भवति। तर्हि विकल्पद्वयमेव आसीत्, निर्विषयकस्य वा आत्मत्वं सविषयकस्य वा ज्ञानस्य आत्मत्वं। निर्विषयकस्य ज्ञानस्य आत्मत्वं न स्वीकर्तुं शक्यं निर्विषयकस्य ज्ञानत्वे प्रमाणाभावात्। सविषयकस्य ज्ञानस्य आत्मत्वं स्वीकर्तुम् इत्यपि न भवितुमर्हति। कुतः? सविषयकत्वस्य अननुभवात्। अतः विज्ञानादिभिन्नः कश्चन नित्यः आत्मा इति सिद्धं भवति। विज्ञानादिभिन्नः कश्चन नित्यः आत्मा इति सिद्धं भवति। अर्थात् अयम् अभिप्रायः, यदि तावत् या पंक्तिः उपदर्शिता उपनिषदः
सत्यं ज्ञानमनन्तं ब्रह्म किं वा अविनाशी वारे अयमात्मा तेन श्रुतिवाक्येन उपनिषद्वाक्येन आत्मनः अविनाशित्वं प्रदर्शितं भवति। तेन तु आत्मनः ज्ञानरूपता प्रदर्शिता न भवति। पुनश्च सत्यं ज्ञानमनन्तं ब्रह्म इत्यपि श्रुतिः आत्मनः ज्ञानरूपतां नैव प्रतिपादयति। तत्रापि युक्तिमाह विज्ञानादिभिन्नो नित्यात्मा इति सिद्धं। तर्हि विज्ञानादिभिन्नः कश्चन नित्यः आत्मा अस्ति इति सिद्धं भवति। सत्यं ज्ञानमनन्तं ब्रह्म इति यद् वाक्यमस्ति तद् वाक्यमपि आत्मनः ज्ञानरूपतां नैव प्रतिपादयति इति ग्रन्थकारः वदति। कथं तावत् सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यम् आत्मनः ज्ञानरूपतां न प्रतिपादयति। तत्राह सत्यं ज्ञानमिति वस्तुतः आत्मपरं नास्त्येव, ब्रह्मपरमिदं वाक्यं। जीवे तु नोपयुज्यते। जीवे तु सत्यं ज्ञानमनन्तं ब्रह्म इति जीवे न उपयुक्तं भवति। अर्थात् सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यं जीवाद् योजयितुं नैव शक्यं। यतो हि जीवे अस्य वाक्यस्य यः अर्थः तस्य अर्थस्य समन्वयः न भवितुमर्हति। तदेवाह सत्यं ज्ञानमिति तर्हि किं भवति? तत्र उच्यते सत्यं ज्ञानमनन्तं ब्रह्म इति यद् वाक्यमस्ति तद्वाक्यं ब्रह्मपरमस्ति, जीवे तु तन्नोपयुज्यते। अर्थात् सत्यं ज्ञानमनन्तं ब्रह्म इति रीत्या ब्रह्मणः सत्यता प्रतिपादिता भवति, ब्रह्मणः ज्ञानरूपता प्रतिपादिता भवति। ज्ञानरूपता न वस्तुतः अपितु ज्ञानाधिकरणता, तथैव सत्यता, अनन्तात्मकता, अनन्तरूपता, एतत् सर्वं यदपि प्रतिपादितं भवति ज्ञानस्य आत्मनः, तत्सर्वमपि वस्तुतः जीवविषयकं न भवति, अपितु ब्रह्मविषयकं भवति, परमात्मविषयकं भवति। सत्यं तदेवाह सत्यं ज्ञानमिति ब्रह्मपरं, जीवे तु नोपयुज्यते। तर्हि ब्रह्मपरमिदमस्ति, तर्हि अस्य उपयोगः जीवे न भवति। कथम् उपयोगः जीवे न भवति? ज्ञानसुखित्वादिभिर्जीवानां भेदसिद्धौ सुतराम् ईश्वरभेदः। ज्ञान अज्ञान सुखित्वादिभिः जीवानां भेदसिद्धौ, तर्हि जीवानां भेदसिद्धिर्भवति। कथं जीवानां भेदसिद्धिर्भवति? ज्ञानेन अज्ञानेन। कश्चन ज्ञानी भवति, कश्चन अज्ञानी भवति। पुनश्च सुखित्वमपि भवति, कश्चन सुखी भवति, कश्चन दुःखी भवति। तर्हि एतत्तु सर्वम् अस्माकं सर्वेषामपि अनुभवगतमस्ति। तर्हि ज्ञानाज्ञानसुखित्वादिभिर्जीवानां भेदसिद्धिर्भवति। यदि जीवाः भिन्नाः तर्हि एतादृशाः जीवाः परमात्मस्वरूपाः न भवितुमर्हन्ति, ते ईश्वरस्वरूपाः न भवितुमर्हन्ति। अत एव भेदसिद्धौ जातायां सुतराम् ईश्वरभेदः। ईश्वरात् तस्य भेदः निश्चित एव भवति। ईश्वरः अन्यः, तस्य जीवः अन्यः। तर्हि जीवेश्वरयोः कश्चन भेदः अवश्यमेव स्वीकर्तव्यः। तर्हि जीवेश्वरयोः यदि भेदः स्वीकृतः तर्हि अद्वैतवेदान्तसरणिस्तु दूरे गता। यतो हि अद्वैतवेदान्तसिद्धान्तानुसारं जीवस्य परमात्मनश्च ऐक्यं विवक्षितं भवति, अद्वैतवादः भवति। तर्हि अद्वैतस्तु न प्रतिपादयितुं शक्यः युक्तिविरुद्धत्वात्। तदेवाह ज्ञानाज्ञानसुखित्वादिभिर्जीवानां भेदसिद्धौ परमात्मा तावत् ज्ञानवान् भवति, जीवात्मा तावत् अज्ञानवान् भवति। परमात्मा तावत् सुखदुःखादिरहितः, जीवस्तु सुखदुःखादिसमन्वितः इति रीत्या तत्र जीवाद् ईश्वरस्य भेदसिद्धिर्निर्व्यूढा। अर्थात् जीवात् परमेश्वरस्य भेदस्तु सुतरां सिद्धः भवति। तर्हि यदि भी जीवः ईश्वराद् भिन्नः अस्ति तर्हि तत्र बन्धमोक्षव्यवस्था कथं भवेत् इति प्रश्नः सम्भवति। तत्र वस्तुतः
भेद सिद्धौ एव बंध मोक्षादि व्यवस्था भवितुमर्हन्ति। यदि भेदः न सिद्धश्चेत् तर्हि तादृशी बंधमोक्षादि व्यवस्था न भवितुमर्हति। तत्र कारणमिदं यद् भेद सिद्धौ सुतराम् ईश्वरात् जीवस्य भेदः, जीवः भिन्नः ईश्वरः भिन्नः इतरीत्या जीवेश्वरयोः सुतरां भेदः भवति। अन्यथा बंधमोक्ष व्यवस्था अनुपपत्ते। यदि एवं न स्यात् चेत् तर्हि बंधमोक्ष व्यवस्था अनुपपन्ना। अर्थात यदि तावद् अद्वैतवादः स्वीकृतः, यदि तावत् अद्वैत सिद्धान्तः स्वीकृतः, तर्हि बंधमोक्ष व्यवस्था कथं भवेत्? बंधमोक्ष व्यवस्था न भवितुमर्हति। तत्र कारणमिदं यत् एकः बद्धः भवति, अपरस्तु मुक्तः भवति। यदि एक एव विद्यते संसारे तर्हि कः बद्धो भवेत्, कश्च मुक्तो भवेत्? तर्हि बंधमोक्ष व्यवस्था न भवितुमर्हति। अर्थात एवं न भवितुमर्हति यदि यत् एकः कश्चन बद्धः अपरः कश्चन मुक्तः। यदि एकोऽपि मुक्तश्चेत् तर्हि सर्वेऽपि प्राणिनः मुक्ताः भविष्यन्ति। यतोहि मुक्तयोः कश्चन भेदः नास्ति। यस्तावद् मुक्तः स एव बद्धः। तर्हि द्वयोः भेदस्य सर्वथा अभावात् मोक्षकाले अर्थात यदि द्वयोः कश्चन भेदः नास्ति तर्हि एकस्य मोक्षदशायां सर्वोऽपि लोकः मुच्येत, परन्तु नैवं भवति। एकस्य मोक्षे सत्यपि सर्वोऽपि लोकः मुक्तो न भवति। अतः एव बंधमोक्ष व्यवस्था अनुपपन्ना। तर्हि बंधमोक्ष व्यवस्थायाः उपपादनार्थं जीवेश्वरयोः भेदः स्वीकर्तव्यः भवति। तदेवाह भेद सिद्धौ सुतराम् ईश्वर भेदः, अन्यथा बंधमोक्ष व्यवस्था अनुपपत्ते। तर्हि एवम् आगतं यद् वस्तुतः जीवेश्वरयोः कश्चन भेदः अस्ति। जीवः अन्यः भवति, जीवः अन्यः भवति, परमेश्वरस्तु कश्चन अन्यः भवति। द्वयोः यदि भिन्नता अस्ति चेत् तर्हि द्वयोः भिन्नतायां तर्हि पूर्वं यदुक्तं जीव ब्रह्मणोः यः अभेदः प्रतिपादितः, अभेद प्रतिपादिकाया श्रुतिः तत्त्वमसि अहमात्मा ब्रह्म इत्याद्याकाराः याः श्रुतयः सन्ति तासां श्रुतीनां कथं प्रामाण्यं भवेत् इति प्रश्नः। तं प्रश्नं समाधातुम् अत्र उच्यते श्री योऽपीश्वराभेदबोधको वेदः सोऽपि तदभेदेन तदीयत्वं प्रतिपादयन् स्तौति अभेदभावनैव यतितव्यम् इति वदति। उच्यते यस्तावद्वेदः ईश्वराभेदबोधकः, अर्थात यस्तावद्वेदः ईश्वरस्य जीवाभेदं बोधयति, ईश्वरस्य जीवाभेदं प्रतिपादयति, सः ईश्वराभेदबोधको वेदः वस्तुतः तस्य कः अभिप्रायः? यतोहि तत्र एवं श्रूयते अहं ब्रह्मास्मि, तत्त्वमसि, अयमात्मा ब्रह्म। तर्हि एतानि वाक्यानि एतादृशानि सन्ति अन्यान्यपि वाक्यानि। तेषां वाक्यानाम् अर्थः कः भवेत्? कम् अर्थम् आदाय तेषां वाक्यानां सामञ्जस्यं स्थापनम् इति प्रश्नः समायाति। तत्राह योऽपि ईश्वराभेदबोधको वेदः, तत्र उच्यते ईश्वराभेदबोधकोऽपि यः भेदः सः वेदोऽपि वस्तुतः ईश्वराभेदं न प्रतिपादयति। अर्थात ईश्वराभेदबोधकः वेदः वस्तुतः ईश्वराभेदप्रतिपादने तस्य सामर्थ्यं नास्ति। कुतः सामर्थ्यं नास्ति? तत्र तु स्पष्टता विद्यते कुतः सामर्थ्यं नास्ति। तत्र कारणमिदं यत् ईश्वरस्य अभेदं यः बोधयति, या श्रुतिः ईश्वराभेदं बोधयति तस्याः श्रुतेः प्रामाण्यं तथा न भवति। अर्थात तत्र अभिधार्थे तस्याः श्रुतेः प्रामाण्यं न भवति। कुतः? अभिधेयस्यार्थस्य बाधितत्वात्। तर्हि यत्र अभिधेयार्थः बाधितो भवति तत्र तावत्
लक्ष्यार्थः एव गृहीतः भवति। अत एव योऽपि ईश्वराभेदबोधको वेदः, तर्हि ईश्वराभेदप्रतिपादनेन किं जायते, किं बोध्यते, तदाह सोऽपि वस्तुतः ईश्वराभेदं न प्रतिपादयति। अर्थात एतादृशानां वाक्यानां तात्पर्यम् ईश्वराभेदप्रतिपादने नास्ति, अपितु ईश्वराभेदभावनयैव यज्ञं कर्तव्यं, भजनादिकं कर्तव्यम् इति प्रतिपादयस्तत् स्तौति। तदेव सोऽपि तदभेदत्वेन तदीयत्वं प्रतिपादयन् स्तौति, अभेदभावनैव यतितव्यम् इति वदति। अर्थात् तत्र एवं कथनस्य किं प्रयोजनं, यतो हि सामान्यतयापि यदि एवं विज्ञायते यत् तत्र सामान्यतयापि तथा स्वीकारेपि तत्र स्थितिर्भवति, अभेदभावना या अभेदस्तु न स्वीकर्तुं शक्यः जीवपरमात्मनोः। जीवस्य अल्पज्ञत्वात् परमात्मनस्तु सर्वज्ञत्वात् विपरीतगुणवत्वात् द्वयोः अभेदः न भवितुमर्हति। जीवस्तु बद्धः, परमेश्वरस्तु मुक्तः। तर्हि परमेश्वरः मुक्तः, जीवः बद्धः, तर्हि बद्धमुक्तयोः ऐक्यता कथं भवेत्, ऐक्यं कथं भवेत्। जीवस्य ब्रह्मणः पर अत्यन्तं भिन्नत्वात् द्वयोः गुणः भिद्यन्ते, एकः अल्पज्ञः अपरस्तु सर्वज्ञः। तर्हि अनया रीत्या यदि भेदः विद्यते तर्हि भेदे सति कथं तावत् अभेदप्रतिपादनं भवितुमर्हति। तत्राह सोऽपि यत् तावत् अभेदप्रतिपादनं तदपि वस्तुतः अभेदप्रतिपादनार्थं तत् अभेदप्रतिपादनं नास्ति, अपितु साधनाप्रतिपादनार्थम् अभेदप्रतिपादनम् अस्ति। अर्थात् अभेदभावनयैव अयतितव्यम्। अर्थात यदि परमेश्वराराधनम् अभेदभावनयापि क्रियते तर्हि अभेदभावनया कृतमपि परमेश्वराराधनं मुक्तिं भुक्तिं च प्रददाति। अत एव सोऽपि तदभेदेन तदीयत्वं प्रतिपादयन् स्तौति, अभेदभावनयैव यतितव्यम् इति वदति। तथा च अभेदभावनया एव यज्ञः, तत्र अभेदभावनया एव प्रयत्नः करणीयः, पूजा करणीया, भावना करणीया, अभेदभावनया एव ईश्वरविचारः करणीयः, तेनापि मुक्तिर्लभ्यते। अत एव तत्र यदुक्तं ग्रन्थकृता तस्य समर्थनाय श्रुतिवाक्यं प्रमाणीक्रियते। सर्वे आत्मानः समर्पिताः, तत्र इदं वाक्यं भवति, सर्वे आत्मानः समर्पिताः। अर्थात् सर्वेपि आत्मानः वस्तुतः समर्पिताः सन्ति इति श्रूयते। मोक्षदशायाम् अज्ञाननिवृत्तौ अभेदो जायते इत्यपि न। तत्र कश्चन यदि एवं वदेत् यत् संसारदशायां जीवब्रह्मणोः भेदः भवति, परन्तु मोक्षदशायां जीवब्रह्मणोः भेदः विनष्टः भवति, जीवब्रह्मणोः अभेदः भवति, यदि एवं कश्चन ब्रवीति चेत् तर्हि नेदम् अपि मतं सम्यक्। तत्र कारणं किं? तत्र उच्यते मोक्षदशायाम् अज्ञाननिवृत्तौ अभेदो जायते इत्यपि न। कुतः? भेदस्य नित्यत्वेन नाशः सम्भवः। तत्र कारणमिदं भवति यत् भेदस्तावत् वस्तुतः नित्यो भवति, तत्र केवलम् अभावद्वयम् एतादृगस्ति यद् अनित्यमस्ति। यथा प्रागभावः तथा च ध्वंसः। ध्वंसस्तावत् एकवारम् उत्पन्नः, उत्पत्त्यनन्तरं तु सर्वदा भवति, उत्पत्त्यनन्तरं तु तस्य पुनः अभावो न भवति, उत्पत्त्यनन्तरं तु स्वध्वंसः सर्वदा एव भवति। परन्तु प्रागभावः यदा प्रारम्भकालात् अनादिकालात् विद्यते, परन्तु घटस्य प्रागभावः अस्ति चेत् तर्हि घटे उत्पन्ने घटप्रागभावः विनष्टः भवति। तर्हि अनया रीत्या तत्र सर्वत्रापि केवलम् अभावद्वयमेव तादृगस्ति यद् विनाशयितुं शक्यम्, उत्पादयितुं च शक्यं। परन्तु अत्र अभेदभावनया
यद् प्रतिपादितमस्ति मोक्षदशायाम् अज्ञाननिवृत्तौ अभेदः जायते इति यदि कश्चन ब्रवीति चेत् तर्हि नैतत् सङ्गतमस्ति। यतोहि मोक्षदशायाम् अज्ञाननिवृत्तौ सत्यामपि अभेदो न भवितुमर्हति भेदस्य नित्यत्वात्। यदि भेदः नित्यः तर्हि भेदस्य नाशः न भवितुमर्हति। भेदस्य नाशे असति स भेदः सर्वतैव तिष्ठति, कदाचिदपि तस्य भेदस्य विनाशः न भवति। स भेदः सर्वदैव अस्माकं पुरस्तात् विद्यमानः भवति। तर्हि तदेवाह भेदस्य नित्यत्वेन नाशः सम्भवात्। भेदनाशेपि अस्तु नाम तुश्चित् दुर्जनन्यायेन यदि कदाचित् एवं स्वीकुर्मः अपि यत् भेदस्य विनाशः भवति, परन्तु भेदस्य नाशेपि व्यक्तिद्वयं तु स्थास्यत्येव। यद् व्यक्तिद्वयमस्ति तद् व्यक्तिद्वयं तु भविष्यत्येव। तत्र द्वयोः व्यक्त्योः ऐक्यं न भवितुमर्हति। तदेव भेदनाशेपि व्यक्तिद्वयं स्थास्यत्येव। न च द्वित्वमपि नश्यति इति वाच्यं। तत्र प्रश्नः समुपस्थाप्यते, भोः तत्र न केवलं भेदः नष्टो भवति अपितु ईश्वरजीवयोर्विद्यमानं यद् द्वित्वमस्ति तद् द्वित्वमपि नश्यति इति वाच्यम् इति वक्तुं शक्यं। तर्हि द्वित्वमपि नश्यति चेत् तर्हि द्वित्वं नास्ति चेत् तर्हि अभेदः भविष्यत्येव, अद्वैतवादः भविष्यत्येव। यतोहि अद्वैतो नाम द्वैतस्य अभावः, अद्वैतो नाम द्वैताभावः। तो द्वैतस्य निषेधः करणीयः। तर्हि द्वित्वमपि नश्यति चेत् यदि द्वित्वं नश्यति चेत् तर्हि द्वित्वस्य अभावात् तत्र एक एव भविष्यति, अद्वैतं भविष्यति इति अभिप्रायः। तत्राह न च द्वित्वमपि नश्यति इति वाच्यं। द्वित्वमपि नश्यति इति यदि भवान् वक्तुम् इच्छति तर्हि नैतदपि शक्यं। कुतः? यतोहि भवतां यद् ब्रह्म अस्ति तद् ब्रह्म निर्धर्मकमस्ति। निर्धर्मकं नाम ब्रह्मणि कश्चन धर्मः नैव विद्यमानः भवति, ब्रह्मणि कश्चन धर्मः नैव स्थितः। यथा पश्यतु, घटः अस्ति तर्हि घटे एकः धर्मः अस्ति घटत्वं, घटे अपरः धर्मः अस्ति गन्धः। तर्हि गन्धः गुणात्मकः तत्र धर्मः विद्यते, तथैव क्रियात्मकोऽपि धर्मस्तत्र विद्यते। तर्हि अनेकत्र धर्माणां सत्वं भवति, परन्तु वेदान्तिभिः यद् ब्रह्म स्वीक्रियते तद् ब्रह्म वस्तुतः निर्धर्मकं भवति। निर्धर्मकं नाम धर्मशून्यं भवति। ब्रह्मणि कश्चन धर्मः नैव तिष्ठति। तर्हि निर्धर्मके ब्रह्मणि सत्यत्वाभावेपि, निर्धर्मके ब्रह्मणि यदि सत्यत्वं नास्ति तर्हि तदानीमपि, अर्थात् वेदान्तिनः किं वदन्ति, तत्र वेदान्तिनां विषये एषः आक्षेपः वस्तुतः अत्र प्रतिपाद्यते। यत् भवान् वदति यद् ब्रह्म सदस्ति, ब्रह्म सत्यम् एवमुच्यते, ब्रह्म सत्यं जगन्मिथ्या। तर्हि ब्रह्म सत्यम् इति भवान् वदति, अर्थात् ब्रह्म सत्यम् इति कथनेन किम् आयाति, यद् ब्रह्मणि सत्यत्वम् अस्ति। तर्हि ब्रह्मणि सत्यत्वम् अस्ति नाम सत्यत्वं कश्चन धर्मः अस्ति, स धर्मः ब्रह्मणि विद्यते इति अभिप्रायः। परन्तु तत्र समस्या अस्ति, ब्रह्मणि सत्यत्वं न भवितुमर्हति। कुतः? सत्यत्वस्य ब्रह्मणि कदाचिदपि विद्यमानता न भवितुमर्हति। ब्रह्मणः निर्धर्मकत्वात्। निर्धर्मके ब्रह्मणि सत्यत्वम् असत्यत्वं वा किमपि कथं भवेत्? न कथञ्चिदपि भवितुमर्हति। अत एवाह तर्हि ब्रह्मणि सत्यत्वं नास्ति, ब्रह्मणि सत्यत्वं नास्ति तदानीमपि भवान् एवं वदति यत् ब्रह्मणः सत्यत्वव्यवहारः भवति। ब्रह्मणि सत्यत्वाभावेपि ब्रह्मणि सत्यत्वव्यवहारः जायते। तर्हि तदेवाह ब्रह्मणि सत्यत्वाभावेपि भवान् वदति ब्रह्मणि यद्यपि सत्यत्वं नास्ति परन्तु ब्रह्म सत्यस्वरूपमस्ति, अत एव ब्रह्म सत्यम् इत्युच्यते। तदितिवत् तथैव द्वित्वाभावेपि व्यक्तिद्वयात्मकौ तौ इति सुवचत्वात्। तथैव द्वित्वं यद्यपि नास्ति ब्रह्मणि जीवे च,
तर्हि यथा भवान् वदति सत्यत्वं नास्ति तदानीमपि ब्रह्म सत्यं, तथैव एवं वक्तुं शक्यं यत् जीवब्रह्मणोः द्वित्वं नास्ति, परन्तु जीवब्रह्मणि द्वे स्तः इति तु भविष्यत्येव। तदेव तव निर्धर्मके ब्रह्मणि सत्यत्वाभावेपि सत्यं स्वरूपं तत् नाम ब्रह्म, सत्यस्वरूपं ब्रह्म इतिवत् द्वित्वाभावेपि व्यक्तिद्वयात्मकौ तौ इति वक्तुं शक्यं सुवचत्वात्। मिथ्यात्वाभावो अधिकरणात्मकस्तत्र सत्यत्वम् इति चेत् तत्र वस्तुतः एवं वेदान्तिनः वदन्ति यत् जगत् सर्वं मिथ्या अस्ति, तर्हि मिथ्या अस्ति जगत् सर्वं, तर्हि मिथ्यात्वाभावः, ब्रह्मणि मिथ्यात्वं नास्ति। जगति मिथ्यात्वम् अस्ति, ब्रह्मणि तु मिथ्यात्वं नास्ति, तर्हि मिथ्यात्वाभावः ब्रह्मणि विद्यते। मिथ्यात्वाभावः वस्तुतः अधिकरणस्वरूपः। तर्हि ब्रह्मणि सत्यत्वं यत् प्रतीयते, सत्यत्वं यद् व्यवह्रियते, तत् सत्यत्वं वस्तुतः भावरूपः कश्चन धर्मः न भवति, अपि तु अभावरूपः कश्चन धर्मः भवति। तर्हि अभावरूपः यः धर्मः, स धर्मः सत्यत्वरूपः, मिथ्यात्वाभावरूपः धर्मः ब्रह्मणि विद्यते। स मिथ्यात्वाभाव एव वस्तुतः सत्यत्वमस्ति इति चेत् तर्हि मिथ्यात्वाभावो अधिकरणात्मकस्तत्र सत्यत्वम् इति चेत् यदि एवं समाधातुं भवान् प्रयतते तदाह एकत्वाभावः व्यक्तिद्वयात्मकः द्वित्वम् इत्यपि उच्यताम्। तर्हि एवमपि वक्तुं शक्यं यत् एकत्वाभावः व्यक्तिद्वयात्मकः अस्ति, स एकत्वाभावः यः व्यक्तिद्वयात्मकः स एव द्वित्वं भवति, सैव द्वित्वसंख्या भवति इति वक्तव्यं। तर्हि तत्राह प्रत्येकम् एकत्वेपि पृथिवी जलयोर्न गन्ध इति वत् उभयं नैकम् इत्यस्य सर्वजनसिद्धत्वात् उच्यते। पश्यतु, प्रत्येकम् एकत्वेपि प्रत्येकं पृथिवीपि एकं भवति, एका भवति, जलमपि एकं भवति, परन्तु प्रत्येकम् एकत्वेपि पृथिव्यां गन्धः अस्ति, जले गन्धः नास्ति। तदानीमपि एवम् उच्यते पृथिवी जलयोर्न गन्धः, अर्थात् पृथिवी जलयोर्न गन्धः इति प्रोच्यते। इतिवत् उभयं नैकम् इत्यस्य सर्वजनसिद्धत्वात्, अर्थात् यद्यपि एकस्मिन् गन्धः अस्ति, परन्तु पृथिवी जलयोर् गन्धः नास्ति। यथा पश्यतु, कश्चन एकः गच्छति, रामः गच्छति, लक्ष्मणः न गच्छति, तदानीमपि एवं वक्तुं शक्यं लक्ष्मणौ उभौ अपि न गच्छतः, यद्यपि एकः गच्छति अपर एव न गच्छति, परन्तु उभौ न गच्छतः इति वक्तुं शक्यते। तथा भवत्येव अस्माकं सर्वेषां प्रामाणिकानां व्यवहारः। तथैव अत्राह प्रत्येकम् एकत्वेपि यद्यपि प्रत्येकम् एकत्वं विद्यते, परन्तु पृथिवी जलयोर्न भेदः न गन्धः, पृथिवी जलयोर्गन्धः नास्ति इति रीत्या इतिवत् उभयं नैकम् इति सर्वजनसिद्धत्वात्। यथा पृथिवी जलयोर्न गन्धः इति व्यवहारः भवति, तथैव उभयम् एकं न भवति इत्यपि व्यवहारः भवति। द्वयोः सर्वथा भिन्नत्वात् द्वयोः एकता न भवितुमर्हति, उभयं नैकम् इति सर्वजनसिद्धम्। तर्हि यदि एवमस्ति चेत् जीवब्रह्मणोः यदि ऐक्यं नास्ति चेत् तर्हि कथं तावत् श्रुतौ जीवब्रह्मणोः ऐक्यं प्रतिपादितं, कथं तावदेवं प्रोक्तं तत्त्वमसि अहं ब्रह्मास्मि, कथमेवं वक्तुं शक्यं? यतोहि ब्रह्म तु परमात्मा भवति, ब्रह्म परमात्मा, पुनश्च जीवः भवति स तु अल्पज्ञः भवति, ब्रह्म सर्वज्ञः, जीवस्तु अल्पज्ञः। अल्पज्ञ सर्वज्ञयोः अभेदः कथं भवेत्? यदा एकः अल्पज्ञः अपरस्तु सर्वज्ञः, द्वयोः अभेदः न भवितुमर्हति। तदेवाह तर्हि द्वयोः अभेदः नास्ति, तर्हि पुनश्च द्वयोः एकता नास्ति,
द्वयोः ऐक्यं न भवति, द्वयोः परमात्मरूपता न भवति, आत्मरूपता न भवति, ब्रह्मरूपता न भवति इति सिद्धमस्ति। तर्हि यदि एवमस्ति द्वयोः अभेदः न भवितुमर्हति, तर्हि कथं कारं श्रुतिरेवं वदति यत् अयमात्मा ब्रह्म, अयमात्मा ब्रह्म इति रीत्या आत्मनः ब्रह्मत्वं कथं श्रुतिः प्रतिपादयति? कथं तावत् तत्त्वमसि इति वदन्ति श्रुतिः जीवब्रह्मणोः ऐक्यं प्रतिपादयेत्। कथं तावत् अहं ब्रह्मास्मि इति वाक्यं वदन्ति श्रुतिः अहं प्रत्ययवेद्यस्य ब्रह्म प्रत्ययवेद्यस्य च अभेदं प्रतिपादयितुमर्हति इति प्रश्नः अस्ति आगतः। तत्र उच्यते, तत्र समाधानम् उच्यते। यदि तत्रस्य समाधानं न दीयते चेत् तर्हि अत्यन्तं समस्या। तर्हि तु बहु समस्या भवति यत् द्वयोः अभेदः प्रतिपादिकाया श्रुतिः अस्ति, तस्याः श्रुतेः अप्रामाण्यं भविष्यति। तर्हि अप्रामाण्यं तु वेदस्य नैव स्वीकर्तव्यं, यतोहि भवांस्तु वेदप्रामाण्यं स्वीकरोति, वेदप्रामाण्यवादी भवान्, तर्हि कथं तावत् एतत् स्वीकर्तुं शक्यं? योऽपि तदानीम् अभेदप्रतिपादको वेदः सोऽपि निर्दुःखत्वादिना साम्यं प्रतिपादयति। संपदादिधिक्ये पुरोहितोऽयं राजा संवृत्त इतिवत्। उच्यते तदानीम् अभेद प्रतिपादको यो वेदः वस्तुतः सः अभिधया अभेदं न प्रतिपादयति। अर्थात् वेदोपि सर्वथा अभेदेन अभेदमेव न प्रतिपादयति जीवब्रह्मणोः। तर्हि किं करोति वेदः किं करोति तदाह? वस्तुतः वेदः जीवब्रह्मणोः साम्यं प्रतिपादयति। कथं साम्यं प्रतिपादयति? निर्दुःखत्वेन साम्यं प्रतिपादयति। जीवः तदानीं निर्दुःखः भवति, दुःखरहितः भवति। मोक्षावस्थायां जीवः दुःखरहितः भवति, निर्दुःखः भवति। परमात्मा अपि निर्दुःखः, जीवोऽपि निर्दुःखः, अतिरीत्या द्वयोः साम्यं भवति। तर्हि साम्यं प्रतिपादयति। कथं साम्यं प्रतिपादयति? यथा कश्चन पुरोहितः यदा बहुधनसम्पन्नः भवति तर्हि एवं व्यवहारः भवति यत् पुरोहितोऽयं राजा संवृत्तः, अयं पुरोहितः राजा बभूव, राजा सञ्जातः, तर्हि पुरोहितोऽयं राजा संवृत्तः इत्याकारकः यः प्रयोगः भवति स लाक्षणिकः प्रयोगः भवति। तस्य अभिप्रायः भवति अयं पुरोहितः राजा संवृत्तः नाम अयं पुरोहितः राजसदृशः संवृत्तः। तथैव अयमात्मा ब्रह्म इति कथनस्य इदमेव प्रयोजनमस्ति यत् वस्तुतः स आत्मा ब्रह्मस्वरूपः न भवति, ब्रह्मा भिन्नः न भवति, परन्तु ब्रह्मसदृशः अस्ति। तर्हि आत्मा ईश्वरसदृशः अस्ति। अस्मादेव कथं सादृश्यं भवति तत्र आत्मनि ईश्वरस्य? तत्र मोक्षदशायाम् आत्मपरमात्मनोः इदमेव सादृश्यं भवति यत् परमात्मा नित्य दुःखरहितः भवति, तथैव जीवात्मा अपि दुःखरहितः भवति। अतएव दुःखरहितत्वात् तस्य परमात्मसादृश्यं भवति। अतएव इदमेव सादृश्यं मनसि निधाय तत्र एवं प्रोक्तं यत् अयमात्मा ब्रह्म। यथा कश्चन यदि पुरोहितः धनी सञ्जातः तर्हि तत्र प्रयुज्यते एवं इदं वाक्यं यत् पुरोहितोऽयं राजा संवृत्तः। तर्हि पुरोहितः राजा न संवृत्तः अपितु राजसदृशः संवृत्तः। राजवत् धनवत्वात् तस्य राजसादृश्यं भवति। तथैव अत्रापि जीवस्य परमात्मसादृश्यं निर्दुःखत्वेन भवति। अतएव अत्र एवं प्रोच्यते। अतएव वाक्यान्तरमपि अस्ति, श्रुत्यन्तरमपि अस्ति। निरञ्जनः परमं साम्यमुपैति। निरञ्जनः सनात्मा, अञ्जनः पापादयः, पापपुण्यादिकाः। पापं भवति,
पुण्यं भवति। एतत् सर्वमेव उच्यते अंजनम्। अंजनं भवति कृष्णवर्णं भवति। तर्हि निरञ्जनः अंजनरहितः, दोषरहितः, रागद्वेषविरहितः, पुनश्च पापपुण्यविरहितः परमं साम्यम् उपैति, परमं साम्यं प्राप्नोति, परमात्मना सदृशः भवति। तर्हि परमं साम्यम् उपैति इति श्रूयते। तर्हि निरञ्जनः परमं साम्यम् उपैति इति यत् श्रूयते, तस्य तादृशस्य श्रवणस्य किं प्रयोजनं? तेन श्रवणेन किं भवति? तेन श्रवणेन परमात्मना तस्य परमं साम्यं बोधितं भवति। तर्हि परमात्मना परमं साम्यमस्ति। परमं साम्यं दुःखरहितत्वेन। यथा परमात्मा दुःखरहितः तथैव जीवात्मापि दुःखरहितः भवति। अतएव जीव परमात्मनोः साम्यं भवति। अतएव तद्योतयितुम् आह निरञ्जनः परमं साम्यम् उपैति इति। तत्र पुनरपि आह यदि भवान् एवं चिन्तयति यत् परमात्मा ज्ञानसुखात्मा भवति, अर्थात् तत्र यद् वाक्यम् आगतमासीत् सत्यं ज्ञानमनन्तं ब्रह्म, तर्हि सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यं धृत्वा एतद् वाक्यानुसारं परमात्मनः ज्ञानस्वरूपता भवति, परमात्मनः आनन्दस्वरूपता भवति इति यदि भवान् स्वीकर्तुम् उत्सहते तर्हि तदपि सम्यक् नास्ति इति प्रदति। यतोहि ईश्वरोऽपि न ज्ञानसुखात्मा। ईश्वरोऽपि वस्तुतः ज्ञानसुखात्मा न भवति, ज्ञानसुखस्वरूपः न भवति। अर्थात् आत्मनि यथा ज्ञानसुखस्वरूपता, ज्ञानस्वरूपता सुखस्वरूपता नास्ति, तथैव परमात्मन्यपि ज्ञानस्वरूपता सुखस्वरूपता च न विद्येते। तदेव आह ईश्वरोऽपि न ज्ञानसुखात्मा किन्तु ज्ञानादि आश्रयः। ईश्वरः ज्ञानसुखस्वरूपः न भवति, अपितु ज्ञानस्य आश्रयः भवति, पुनश्च सुखस्य आश्रयः भवति। ज्ञानसुखात्मा किन्तु ज्ञानाद्याश्रयः। तर्हि ज्ञानादीनाम् आश्रयः भवति। नित्यं विज्ञानमानन्दं ब्रह्म इत्यादौ विज्ञानपदेन ज्ञानाश्रय एव उक्तः। तर्हि एवम् उच्यते, प्रश्नः भवति यत् यदि अयमेव अर्थः श्रुतिवाक्येन अभीप्सितः तर्हि नित्यं विज्ञानमात्मानन्दं ब्रह्म, नित्यं विज्ञानमानन्दं ब्रह्म इत्यादि वाक्यं नैव प्रयोक्तव्यं, तत्र ज्ञानाश्रयत्वं वक्तव्यं। यतोहि तत्र तु समानविभक्तिकः प्रयोगः लभ्यते। नित्यं विज्ञानम् आनन्दं ब्रह्म। पश्यतु, ब्रह्म इति नपुंसकलिङ्गं भवति। ब्रह्म नित्यमस्ति, विज्ञानमस्ति, आनन्दमस्ति इति तत्र प्रतिपादितं। ब्रह्मणः नित्यता प्रतिपादिता, ब्रह्मणः विज्ञानरूपता प्रतिपादिता, ब्रह्मणः आनन्दरूपता च प्रतिपादिता। तर्हि अनया रीत्या यदि विज्ञानरूपता आनन्दरूपता तत्र प्रतिपाद्यते तत्तु भवान् न स्वीकरोति। भवान् तु वदति यत् जीवस्य विज्ञानरूपता न भवति, आनन्दरूपता न भवति, अपितु जीवस्य विज्ञानाश्रयता भवति, आनन्दाश्रयता भवति। अर्थात् जीवः विज्ञानस्य अधिकरणं भवति, जीवः आनन्दस्य अधिकरणं भवति। तथैव परमात्मापि आनन्दस्य विज्ञानस्य अधिकरणं भवेत् इति स्वीकर्तव्यम्। अर्थात् तत्रापि अनयैव रीत्या कथनं भवेत्, तदाह नित्यं विज्ञानमानन्दं ब्रह्म इत्यादौ विज्ञानपदेन ज्ञानाश्रय एव उक्तः। तर्हि उच्यते सत्यमाह भवान्, यतोहि तत्र विज्ञानपदेन ज्ञानाश्रय एव उक्तः भवति। अर्थात् ज्ञानाश्रयस्यैव विज्ञानपदेन प्रतिपादनं तत्र क्रियते। अर्थात् एवं नोच्यते यत् परमात्मा ज्ञानस्वरूपः भवति, ब्रह्म ज्ञानरूपं भवति इति श्रुतीनां तात्पर्यं नास्ति, अपितु विज्ञानपदेन ज्ञानाश्रयः उक्तः भवति। अर्थात् ज्ञानाश्रयः भवति, ज्ञानाश्रयः भवति ब्रह्म, ब्रह्म ज्ञानाश्रयं भवति, ब्रह्म आनन्दाश्रयं भवति इति तत्र प्रतिपादनमस्ति।
अतएव यतो हि तत्र श्रुतौ अन्यत्र आयाति यः सर्वज्ञः स सर्ववित्, यः सर्वज्ञः स सर्ववित् इत्याद्यनुरोधात्। तर्हि सर्वज्ञत्वं कस्य? सर्वविषयक ज्ञानवत्वात् सर्वज्ञत्वं भवति, सर्वविषयक ज्ञानस्वरूपत्वात् सर्वज्ञत्वं न भवति। तर्हि सर्वविषयक ज्ञानवत्वात् सर्वज्ञता भवति, तथैव अत्र प्रतिपादनात्। तर्हि सर्वविषयक ज्ञानवत्ता एव सर्वज्ञता भवति। अतएव तत्र परमात्मनः ज्ञानस्वरूपता न स्वीकर्तव्या, अपितु परमात्मनः ज्ञानाधिकरणता स्वीकर्तव्या। तदेवाह यः सर्वज्ञः सर्वविद् इत्याद्यनिरोधात्। पुनश्च यदि एवमस्ति चेत् तर्हि तत्र व्याकरणदृष्ट्यापि स्वकीयं वाक्यं समर्थयति। कथं स्वकीयं वाक्यं समर्थयति? तत्र उच्यते आनन्दमित्यस्य यत्र नित्यं विज्ञानम् आनन्दं ब्रह्म इति श्रूयते, तर्हि आनन्दम् इति पदं यदा आयाति तस्य कः अर्थः भवति? तत्र उच्यते आनन्दम् इत्यस्य आनन्दवत् इत्यर्थः भवति। कुतः? अर्ष आदित्वान् मत्वर्थीयोच् प्रत्ययः। अर्ष आदिगणे भवति आनन्दपदस्य पाठः, आनन्दपदस्य पाठात् मत्वर्थीय अर्षादिभ्यो अच् इति सूत्रेण अर्षादिगणे पाठवशात् अच प्रत्ययः भवति। स अच प्रत्ययः मत्वर्थीयः, मतुभर्थीयः भवति। अर्थात् धनवान् इत्यस्य अर्थः यथा धनवतः बोधनाय धनवान् इति उच्यते, तथैव आनन्दपदेन अच प्रत्ययं विधाय आनन्दपदस्य अर्थः आनन्दवत् भवति। आनन्दवान् यः अस्ति तदेव स एव आनन्दपदेन बोध्यते। तर्हि आनन्दम् इत्यस्य आनन्दवत् इत्यर्थः। अर्ष आदित्वान् मत्वर्थीयोच् प्रत्ययः। तत्र युक्त्यन्तरमपि आह। यदि अत्र आनन्दवत् इत्यर्थः बोधनीयो न भवेत् तर्हि आनन्दपदस्य पुल्लिङ्गता स्यात्। आनन्दपदस्य पुल्लिङ्गता भवेत्, अर्थात् मत्वर्थीय अच प्रत्ययानुरोधेनैव आनन्दपदस्य नपुंसकता भवति। अन्यथा तु आनन्दपदस्य पुल्लिङ्गता स्यात्। आनन्दः इति वक्तव्यो भवेत्, परन्तु तत्र आनन्दः इति अनुक्त्वा आनन्दम् इति श्रुत्या पठ्यते, तस्य अयमेव अर्थः भवितुमर्हति यत् आनन्दवत् इति। अर्थात् आनन्दम् इति पदेन आनन्दवद् अर्थः लभ्यते। अतएव नित्यं विज्ञानमानन्दं ब्रह्म इति वाक्येन ब्रह्मणः आनन्दरूपता सिद्धा न भवति, अपितु आनन्दवत्ता सिद्धा भवति। सा आनन्दवत्तापि वस्तुतः सुखस्वरूपतया न भवति, सुखाश्रयतया न भवति। सुखकारणीभूतस्य धर्मस्य दुःखकारणीभूतस्य अधर्मस्य च परमात्मनि अभावात्। तर्हि परमात्मनि कथम् आनन्दवत्ता भवितुमर्हति? तत्रापि आह अर्षादित्वान् मत्वर्थीयो अच प्रत्ययः अन्यथा पुल्लिङ्गत्वापत्तेः। आनन्दोऽपि दुःखाभावे उपचर्यते। उच्यते भोः आनन्दपदस्य लाक्षणिकः प्रयोगः दुःखाभावे भवति। यदि कश्चन दुःखी अस्ति, तस्य दुःखस्य यदा विनाशः सञ्जातः, यदा तस्य दुःखस्य दूरीकरणं सञ्जातं, तदा स जनः वदति सुखी अहं संवृत्तः। तर्हि सुखित्वसम्पत्तिर्या भवति, सा सुखित्वसम्पत्तिः कथं भवति? तत्र वस्तुतः दुःखाभावेऽपि सुखित्वसम्पत्तिर्भवति। यदा कश्चन भारं वहति, भारवहन काले भारेण पीडितः सन् भारं यदा भूमौ निक्षिपति, तदा सः एवं चिन्तयति यत् अहं सुखी संवृत्तः, भाराद्यपगमे सुखी संवृत्तोऽहम् इतिवत्। तथैव जीवोऽपि सुखी संवृत्तः, सुखी संपद्यते तदानीं यदा दुःखानाम् अभावः भवति तदा। आनन्दोऽपि दुःखाभावे उपचर्यते, भाराद्यपगमे सुखी संवृत्तोऽहम् इतिवत्। अस्तु वा। यदि च भवान् तत्र परमात्मनि आनन्दं स्वीकर्तुम् इच्छति, अर्थात् भवतां यदि अयमाशयः यत् परमात्मनि आनन्दमस्ति, तर्हि स्वीकरोतु आनन्दम्। आनन्दाश्रयता परमात्मना स्वीकृता अपि भवेत्। तत्रापि
काचित् समस्या नास्ति। अस्तु वा तस्मिन् आनन्दो न तु असौ आनन्दः, तदानीमपि तस्य आनन्दात्मकता न भवति, आनन्दाश्रयता भवति। असुखम इति श्रुतेः, यतोहि कुतः तत्र, यतोहि तत्र श्रुतिरेवम् आयाति असुखम इति वदति। असुखम इति वदति तया श्रुत्या इदं सुस्पष्टतया प्रतीयते यत् सुखभिन्नता भवति परमात्मनः। तर्हि अत्र आनन्दरूपता प्रतिपाद्यते, अन्यत्र तु सुखभिन्नता प्रतिपाद्यते। तर्हि आनन्दसुखयोः कश्चन भेदः वस्तुतः नास्ति। तर्हि इदं विरुद्धं वाक्यं भवति। एकत्र श्रुतिः भगवती वदति यत् आनन्दं ब्रह्म, अपरत्र तु वदति असुखं ब्रह्म। तर्हि द्वयोः सामञ्जस्यं न भवेत्, तत् सामञ्जस्यं तु स्थापनीयम्। अतएव असुखम् इति पदस्य अर्थः भवति सुखभिन्नं। तर्हि सुखभिन्नत्वं यदि स्वीक्रियते चेत् तर्हि परमात्मनः असुखवत्ता, परमात्मनः सुखभिन्नता सर्वथापि स्वीकर्तव्या। तत्र कश्चन एवं वदेत् चेत् असुखम् इति पदस्य अयमर्थः भवति न विद्यते सुखं यस्य इति असुखम्, अर्थात् तस्य सुखं नास्ति, अर्थात् तस्य सुखं नास्ति, स स्वयमपि सुखस्वरूपः इति कथनार्थम् असुखम् इति पदं प्रयुक्तमस्ति इति कश्चन वदति चेत् तदा आह इति चेत् न। क्लिष्टकल्पना पत्तेः, तर्हि एषा कल्पना क्लिष्टा कल्पना भवति, अर्थात बहुब्रीहि समास कल्पना क्लिष्टा कल्पना भवति, नय तत्पुरुष समास कल्पना सरला कल्पना भवति, तथैव स्वीकर्तव्यम्। तर्हि कल्पना याम क्लिष्ट कल्पना एव न भवति, अपितु तत्र किञ्चित् अन्यदपि असामञ्जस्यं भवति। किं तत् असामञ्जस्यम् उच्यते प्रकरण विरोधात्। तस्मिन् यस्मिन् प्रकरणे असुखम् इति पठितमस्ति तस्मिन् प्रकरणे असुखम् इति वाक्येन इति पदेन न विद्यते सुखं यस्य इति बोधने तात्पर्यं नास्ति। अतएव प्रकरण विरोधात्। तर्हि किं स्वीकर्तव्यम्? आनन्दम् इत्यत्र मत्वर्थीयाच् प्रत्ययः विद्यते, स मत्वर्थीयाच प्रत्ययः आनन्दवद् इति अर्थं बोधयितुमेव प्रोक्तः अस्ति। अतएव असुखम् इत्यस्य न विद्यते सुखं यस्य इति बोधः न भवितुमर्हति, इति अर्थः न संभवति। तर्हि एवं सिद्धान्तः समागच्छति यत् आत्मा तावत् नित्यविज्ञानात्मकोऽपि न भवितुमर्हति। परमात्मा कदाचित् नित्यविज्ञानात्मकः स्यात्, परन्तु सोऽपि नित्यविज्ञानात्मकः नास्ति, नित्यविज्ञानाश्रयः भवति। सः अपि नित्यविज्ञानादि आश्रयः अस्ति, सोऽपि नित्यविज्ञानात्मकः नास्ति। तर्हि नित्यविज्ञानस्य आत्मत्वं न भवति इति संक्षेपतः अद्वैतवेदान्तिदृष्ट्या आत्मनः स्वरूपं प्रतिपादितं, तस्य खण्डनं तु विहितम्। अग्रे तावत् सांख्यदृष्ट्या प्रतिपादनं, तस्य खण्डनं च विधास्यते। अद्य तावत् अत्रैव विरम्यते।